गात्रं धीभक्त्या यतीन्द्रप्रणं वन्दे रम्यजामातरं मुनिम् वर्णिवेशरमणीयदर्शनं दहासहितुराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। ईशावास्योपनिषदि श्री स्वामिनारायण मूलभाष्यभूतायाः गोपालानंद स्वामी अनुगृहीतायाः सुबोधिनी व्याख्यायाः अनुसन्धानं तत्र क्रमप्राप्त द्वादश त्रयोदश चतुर्दश मंत्राणां व्याख्यानं भाष्यं तदादौ तत्प्रकरणगत भाष्यस्य पारायणं प्रायः अस्मिन् दिने केवलम् एतत् प्रकरणगत भाष्यस्य पारायणमेव भविता आगामि वर्गे तस्य भाष्यस्य अर्थानुसन्धानमिति मन्ये कथमपि प्रयत्नं कुर्मः। अन्धन्तमः प्रविशन्ति इत्यादि उपपादनानन्तरं कोऽयं मार्गः अन्यः मोक्षसाधनार्थम् इति जिज्ञासायां सत्यां स च मार्गः अन्यदेव साधनं तु अन्यदेव विद्यातः अपि अन्यत् अविद्यातः अपि अन्यत् इति उपपाद्य विद्याम् अविद्यां च उभयम् अङ्गाङ्गिभावेन यः वेद सः एव अमृतमश्नुते इति प्रत्यपादि तदिदम् इदानीं पुनरपि ज्ञानकर्मणोः अङ्गाङ्गिभावमेव दृढयन् उक्तमेव अर्थं पुनरपि अस्मासु एतद्विषये स्पष्टप्रतिपत्तिर्भवेत् खलु। यतोहि लोके केवलकर्मावलम्बिनः अनेके केवलज्ञानावलम्बिनश्च अनेके परन्तु तदुभयमपि अङ्गाङ्गिभावेन अनुसन्धानं विनैव उपासनादिकं कुर्वन्ति अतः फलेग्रहिणः न भवन्ति। मोक्षरूपं चतुर्थम् उत्तमोत्तमं च परमपुरुष आराधनरूपं नित्याराधनरूपं परमसुखं न प्राप्नुवन्ति। अतः तमर्थं दृढरूपेण हृदि निधानं कर्तुं पुनरपि उपनिषदि एव तयोः द्वयोः ज्ञानकर्मणोः अङ्गाङ्गिभावमेव पुनरपि आह क्रमान्तरेण आह प्रकारान्तरेण उपपादयति। तत्प्रकरण ग्रन्थभागस्य पारायणम् उक्तमेव ज्ञानकर्मणोरङ्गाङ्गिभावं पुनराह अन्धन्तम इति अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमो यभुसम्भूत्यागुम्भृताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणाय्येनस्तद्विचचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदो भयगुंसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यावृतमश्नुते। न हि जामिता श्रुतीनाम् सम्भूतिरित्युत्पादविनाशशाली कर्म बोध्यते
असंभूतिरिति तच्छून्यम् आत्मस्वरूपमुच्यते। ये असंभूतिम् उपासते किमेभिः कर्मभिः नित्यात्मस्वरूपमेव वयं चिन्तयामः इति ये मोक्षामात्रेण अवधूय कर्म केवल ज्ञाननिष्ठायां प्रवर्तन्ते ते अंधन्तवः प्रविशन्ति। ज्ञाननिष्ठा असिद्ध्या संसारमेव प्राप्नुवन्ति। ये सम्भूत्याम् उकारः उकार एवार्थः सम्भूत्यामेव केवल कर्मण्येव रताः ते ततो भूय अंधन्तमः प्रविशन्ति। विषयव्याकुलचित्ततया नरकमपि प्राप्नुवन्ति। असम्भवात् केवलकर्मणः अन्यदेव मोक्षसाधनमाहुः। सम्भवात् केवलकर्मतः अन्यदेव अन्यदेव मोक्षसाधनमाहुः। असम्भवात् आत्मनः उपास्यमानात् आत्मोपासनात् इत्येतत्। केवल आत्मोपासनादिति भावः। अन्यदेव आहुः मोक्षसाधनम् अन्यदेव आहुः इति शुश्रुमधीराणां येन तद्विचचक्षिरे। पूर्वमन्त्रे एव व्याख्यातमिति कृत्वा व्याख्यातम् इत्युक्तम्। सम्भूतिञ्च विनाशञ्च यस्तद्वेदोभयवंसः। सम्भूतिमित्यवर्णलोपेन असम्भूतिम् आत्मोपासनम् ज्ञाननिष्ठामित्येतत्। विनाशशब्देन उत्पादशब्देन अभिसंहितं कर्मोच्यते। सम्भूतिः उत्पत्तिः। विनाशशब्देन उत्पादशब्देन अभिसंहितं कर्मोच्यते। ज्ञानं कर्म चेत्यर्थः। यस्तद्वेद उभयपुंसः अंगांगिभावेन वेद। विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते। व्याख्यातप्रायम्। अन्यथापि योजनान्तरम् यद्वा एवं मुक्तिसाधनं परमात्मोपासनं योगांगकम् उक्तम्। अथ उपासकेन फलपर्वणोः प्रतिबन्धनिवृत्ति ब्रह्मप्राप्त्योः उभयोः अपि अनुसन्धानं कर्तव्यमिति वक्ष्यन् आदौ एकमात्रानुसन्धानं निन्दति। अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते। धूत्वा शरीरमकृतं कृतात्मा ब्रह्मलोकमभिसम्भवानि इत्यत्र अभिहिता प्राप्तिः सम्भूतिः। ततोऽन्या असम्भूतिः। अब्राह्मणः इत्यादौ यथा ब्राह्मणादन्यः क्षत्रियः सान्निध्यादुपस्थाप्यते तथा प्रकृते ब्रह्मप्राप्तेः अन्या तत्सन्निहिता पूर्वभाविनी प्रतिबन्धकनिवृत्तिरूपा आत्यन्तिकप्रकृति निवृत्तिः असम्भूतिशब्देन उच्यते बोध्यते। तामेव ये उपासते ये प्रकृतिसम्बन्धनिवृत्तिमात्रं फलतया चिन्तयति न ब्रह्मप्राप्तिम् ते अन्धन्तमः प्रविशन्ति। ब्रह्मानुभवरहितं कैवल्यं विशन्ति। ब्रह्मानुभवाभावात् तदन्धन्तमः इत्युपचर्यते। ये आत्यन्तिकप्रकृतिविनिर्मोकचिन्तनं विहाय केवलं ब्रह्मसम्पत्तिमात्रं चिन्तयन्ति ते कस्याप्यलाभेन जीवन्नेव मुक्तो अस्मि इति वादिनः इव ततो भूय इव अन्धन्तमः प्रविशन्ति। उपासकस्य गतिचिन्तनं यथोपासनाङ्गं तथा धूत्वा शरीरमकृतं कृतात्मा ब्रह्मलोकमभिसम्भविष्य इत्युक्तप्रकारेण प्रकृतिनिवृत्ति ब्रह्मप्राप्त्युभयचिन्तनमुपासनाङ्गम्
इति तयोः एकचिन्तनवैधुर्ये अपि अङ्गवैकल्येन उपासना सिद्ध्या पुरुषार्थ अलाभेन एकैकमात्रचिन्तकानां निन्दामात्रे परिश्रमस्य गन्धं तमः प्रविशन्ति इति अन्यदेवाहुः सम्भवात् ब्रह्मप्राप्तिरूपात् फलपर्वणश्चिन्त्यमानात् ब्रह्मप्राप्तिचिन्तनमात्रात् अन्यदेव मोक्षसाधनमन्यदेवाहुः असम्भवात् प्रतिबन्धकनिवृत्तिमात्रात् चिन्त्यमानात् प्रतिबन्धकनिवृत्तिचिन्तनमात्रात् इत्येतत् अन्यदेव मोक्षसाधनमाहुः येन तत् मोक्षसाधनम् अनुसन्धानविशेषम् विचचक्षिरे उक्तवन्तः तेषां धीराणां वचनं शुश्रुमा न केवलम् इष्टप्राप्तिचिन्तनम् अनिष्टनिवृत्तिचिन्तनं वा मोक्षाय किन्तु उभयचिन्तनमवेक्षितम् इति भावः इदमेव स्फुटं कथयति सम्भोतिञ्च विनाशञ्च इति सम्भूतिं ब्रह्मप्राप्तिरूपं फलपर्व विनाशम् आत्यन्तिकप्रकृतिनिवृत्ति रूप प्रतिबन्धकनिवृत्तिरूप फल पर्वान्तरम् उभयं यः सह वेद सह अनुसन्धेयत्वेन वेद सृष्टं व्याख्यातप्राय उभयं सह वेद इत्यर्थः विनाशेन मृत्युं तीर्त्वा सम्भूत्या अमृतमश्नुते इत्यादिवत् पूर्वमेव व्याख्यातप्रायम् इत्यभिप्रायेण उक्तं शिष्टं व्याख्यातप्रायम् इति अग्रे एतदर्थं प्रार्थनाविशेषमाह एतादृशम् उपासनं सिद्ध्येत् खलु तदर्थं परमपुरुषः एव उपायः यावता सः परमपुरुषः स्वां न प्रकाशयति स्वयं मोक्षसाधनं नानुगृह्णाति तावत्पर्यन्तं वयम् उपासनसिद्धिं न प्राप्नुमः सा सिद्धिः भगवदनुग्रहेणैव भवति यतः वयं भगवत्प्रार्थनां कुर्मः चेदेव तत्तादृशं साधनविशेषमपि प्राप्य अनुगृहीताः अपि स्मः अतः तदग्रे प्रार्थनाञ्च उपदिशति हिरण्मयेन पात्रेण इत्यादिना इदानीम् उक्तमेव ज्ञानकर्मणोः अङ्गाङ्गिभावमाह इति कृत्वा तयोः ज्ञानकर्मणोः अङ्गाङ्गिभावं दृढयन् उपपादयति यद्वा इत्यनेन पुनः अत्र फलपर्वणि चिन्तनप्रकारः उच्यते यद्यपि पूर्वतनमन्त्रे एव विद्याविद्ययोः ज्ञानकर्मणोः अङ्गाङ्गिभावः प्रतिपादितः पुनरपि अङ्गाङ्गिभावस्य प्रतिपादनमिति चेत् तत् पुनरुक्तिरूपं खलु भवति इति कदाचित् पुनरुक्तिदोषचिन्तनं केचन कुर्युः यद्यपि पुनरुक्तिर्नास्ति दार्ढ्यार्थं तत्तादृशम् उपदेशादिकं वारं वारम् उपदेष्टव्यं भवति मोक्षसाधनचिन्तनरूपेण विद्यमानत्वात् एतद्विषये दृढतरप्रतिपत्तिः अनिवार्या अतः श्रुतौ एव पुनरपि उपदिश्य तत्तादृशे विषये ज्ञानकर्मणोः अङ्गाङ्गीभावविषये दृढतरप्रतिपत्तिम् उपासकस्य कृते आपादयति नाम तादृशं दृढतरम् अनुचिन्तनं तत्कृते भवेत् इति दृष्ट्या पुनरपि उपदिशति इति कृत्वा पुनरुक्तिदोषविचारः यद्यपि नास्ति तथापि कदाचित् पुनरपि उपदिष्टमेव उपदिशति खलु
इति चिन्ता स्यात् चेत् तदानीं तत्र यद्वा इत्येवं रूपेण व्याख्यानान्तरं च दर्शयन्ति आचार्याः गोपालानन्दस्वामिवर्याः। फलपर्वणि उपासकस्य चिन्तनं कीदृशं भवेत्? प्रकृतिवियोगचिन्तनमपि भवेत्, परमपुरुषप्राप्तिचिन्तनमपि भवेत्। ज्ञातमेव पूर्वं यथा क्रतुरस्मिन् लोके भवति तथेतः प्रेत्य भवति स क्रतुं कुर्वीत। यथा अत्र उपासनं तथैव प्राप्नोति। उपासनम् अत्र यथा न भवति अयथा भवति तर्हि अयथामेव प्राप्नोति। अत्र उपासनसन्दर्भे एषः उपासकः प्रकृतिवियोगचिन्तनं कुर्यात्। एवमेव परमात्मप्राप्तिचिन्तनमपि सततं कुर्यात्। नाम प्रकृतिवियोगचिन्तनपुरस्सरं परमात्मप्राप्तिचिन्तनम् अनवरतं भवति चेत् तदानीमेव परमपुरुषस्य चिन्तनं ध्यानरूपं तैलधारावदविच्छिन्न स्मृति संततिरूपं भवति। अनवरत भगवच्चिन्तने चिन्तनस्य सत्त्वात् उपासकः अयं शरीरवियोगानन्तरं तमेव परमपुरुषम् अवाप्नोति इति सिद्धान्तः। यदि केवलं प्रकृतिवियोगचिन्तनं करोति परमपुरुषस्य अनुसन्धानं न करोति तर्हि परमपुरुषचिन्तनस्यैव अभावात् अनुसन्धानस्यैव अभावात् ध्यानाभावात् उपासनस्यैव अभावात् परमपुरुषं न प्राप्नोति, मोक्षं नाधितिष्ठति। यदि केवलम् उपासनमेव करोति ब्रह्मप्राप्तिचिन्तनमेव करोति तदानीमपि न प्राप्नोति, यतो हि प्रकृतिवियोगः एव नाभूत्। अतः प्रकृतिवियुक्तचिन्तनपुरस्सरं परमपुरुषप्राप्तिचिन्तनं भवेत्। तदत्र संभूति असंभूति शब्दाभ्यां प्रतिपाद्य प्रकृतिवियोगचिन्तनपुरस्सरं परमपुरुषचिन्तनं कुर्यात्। तेनैव एषः प्राप्नोति। यदि एतदुभयम् उभयमपि अङ्गाङ्गिभावेन न भवति तर्हि अपि एषः उपासकः परमपुरुषं नाधिगन्तुं प्राप्नोति। केवल प्रकृतिवियोगचिन्तनेन एषः कैवल्यं प्राप्नोति। यथा नित्यमुक्तः अत्रैव नित्यमुक्तिचिन्तनं कुर्वन् तद्रूपेण भवति। केवल कैवल्याधिकारी एव भवति, मोक्षाधिकारी न भवति। मोक्षलोके एव एकस्मिन् कोणे परमपुरुषचिन्तनाभावात् प्रकृतिवियुक्तः सन् तत्रैव अवस्थितो भवति। तत्कृते इतः अपि नास्ति ततः अपि नास्ति। नाम तत्कृते न मोक्षः नापि संसारः। कदाचित् पुनः संसारं प्राप्नोति चेत् अग्रिमेषु कदाचित् तत्कृते मोक्षस्य वा प्राप्तिः भवितुमर्हति। परन्तु कैवल्याधिकारी तु सर्वथा तुच्छत्वमाप्नोति। अतः तत्तादृशी कैवल्यस्थितिः संसारिणां कृते न भवेत्। अतः उभयचिन्तनम् उपपादयितुं सम्भूतिञ्च असम्भूतिञ्च इत्यादि रूपेण उपपादनं कर्तव्यमासीत्। अतः सम्भूतिमेव चिन्तनं मा कुर्यात्, मा करोतु। असम्भूति च अनुसन्धानमेव मा करोतु। उभयमपि अङ्गाङ्गिभावेन अनुसन्धानं करोतु। तदानीमेव त्वं मोक्षाधिकारी मोक्षम् अधिगन्तुं शक्नोति इति च उपपादयति। एवञ्च तदर्थम् आरब्धम् इदं मन्त्ररत्नं। तद्व्याख्यानं च अग्रे करिष्यति। इदानीं प्रायः समयः अधिकः अभवत्, पूर्णतां च न प्राप्नोति। अतः आगामिवर्गे वयम् अस्य मन्त्रार्थस्य अनुसन्धानादिकं कर्तुं प्रयतामहे।
अनुसंधानं प्रयतामहे। श्रीमते रामानुजाय नमः। जय श्री स्वामीनारायण। और रिकॉर्डिंग बंद करो ब्रिजेश भाई। हाँ गुरुजी, बंद कर दो।